दक्षिण अफ्रीका देशे उपलब्धेन कोरोना विषाणोः नूतन प्रकारेण विश्वस्मिन्नपि विश्वे वर्धिता चिंता। WHO इति विश्व स्वास्थ्य संघटनेन नूतन प्रकारस्य नाम ओमिक्रॉन इति प्रदत्तम्। वैश्विक अभिकरणानि च संकटं प्रति संचेतितानि। दक्षिण अफ्रीका देशे अन्य देशद्वये च उपलब्धस्य कोरोना विषाणोः नूतन प्रकारम् अवलम्ब्य केन्द्र प्रशासनं पूर्णतोदृशा सावधानम्। केन्द्रीय स्वास्थ्य सचिवः सर्वेभ्यः राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च लिखितेषु पत्रेषु एभ्यः देशेभ्यः आगम्यमानेभ्यः सर्वेषां यात्रिणां कठोर निरीक्षणं सुनिश्चेतुं प्रोक्तमस्ति। भारतम् अन्ताराष्ट्रीय वाणिज्यिक यात्री विमानानाम् उड्डयनं दिसम्बर 15तः पुनः प्रारप्स्यते। नागरिक उड्डयन महानिदेशालयः उक्तवान् यत् स्वास्थ्य गृह विदेश मन्त्रालयैः साकं परामर्शस्य अनन्तरम् एषः निर्णयः स्वीकृतः। निम्न माध्यम आययुतेषु देशेषु कोविड रोधी सूच्यौषधवितरणस्य कृते प्रवर्तित अन्ताराष्ट्रीय कार्यक्रमस्य कोवैक्स इत्यस्य कृते सीरम इंस्टीट्यूट ऑफ इंडिया इति समवायेन निर्यातः प्रारब्धः। तत्रैव राष्ट्रव्यापी कोरोना रोधी सूच्यौषधवितरणस्य अभियानस्य कृते देशे अधुना यावत् प्रायः 1.1 कोटि सूच्यौषधानि वितरितानि। रूसस्य राष्ट्रपतिः व्लादिमीर पुतिनः आगामि दिसम्बर मासस्य 6 दिनाङ्के नवदिल्ल्यां प्रधानमन्त्रिणा नरेन्द्र मोदिना साकं 21 भारत रूस वार्षिक शिखर सम्मेलने भागं भजिष्यति। अभिवादये, अहमस्मि सुनीलः जोशी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः विज्ञान भवने द्विदिवसीय संविधान दिवस समारोहस्य उद्घाटनम् अकरोत्। अस्मिन् अवसरे सर्वोच्च न्यायालयस्य सर्वे न्यायाधीशाः, सर्वेषाम् उच्च न्यायालयानां मुख्य न्यायाधीशाः, अन्ये च गणमान्याः उपस्थिताः आसन्। एतस्मिन् अवसरे प्रधानमन्त्री उक्तवान् यत् जनकल्याणं सर्वसाधारणानां सशक्तीकरणं च संविधानस्य मूलभावनायाः अनुरूपम् अस्ति, किन्तु उपनिवेशवादस्य विचारः अद्यापि विकासं प्रबाधते। ऐसे भारत पर पर्यावरण के नाम पर भांति भांति के दबाव बनाए जाते हैं। यह सब उपनिवेशवाद मानसिकता का ही परिणाम है। लेकिन दुर्भाग्य यह है कि हमारे देश में भी ऐसी ही मानसिकता के चलते अपने ही देश के विकास में रोड़े अटकाए जाते हैं। कभी फ्रीडम ऑफ एक्सप्रेशन के नाम पर तो कभी किसी और चीज का सहारा लेकर। हमारे देश की परिस्थितियां, हमारे युवाओं की आकांक्षाएं, सपनों को बिना जाने समझे बहुत सी बार दूसरे देशों के बेंचमार्क पर भारत को तोलने का प्रयास होता है और इसकी आड़ में विकास के रास्ते बंद करने की कोशिश होती है। मुख्य न्यायाधीशः NV रमन्नाः विधायिकायाः कार्यपालिकायाश्च विषये उत्तरदायिता एकम् अभिन्नम् अंगत्वेन प्रतिपादितवान्। अमुना न्यायाधीशेषु जायमानानाम् आक्रमणानां निन्दा अपि विहिता। एतादृशानाम् आक्रमणानां निरोधने प्रयासेषु बलं प्रदेयम् इत्यपि अमुना प्रोक्तम्। Then there are attacks on the judiciary in the media, particularly social media. These attacks appear to be sponsored and synchronized. The law enforcing agency, particularly central agencies, need to deal with such malicious attacks effectively. एतादृशे समये यदा कोरोना संक्रमणम् अल्पीभूतम् इव प्रतीयते तदा दक्षिण अफ्रीका देशे कोरोना संक्रमणस्य नूतन प्रकारस्य उद्भूतिः सर्वान् अपि संचेतयति। अतः नैके देशाः सावधानताचरणम् आरब्धवन्तः सन्ति। चेत् भारतम् अपि घोषितवत् अस्ति यत् कामम् अन्ताराष्ट्रीय विमानानि दिसम्बर 15तः प्रारप्स्यन्ते। परं येभ्यः देशेभ्यः कोरोना भयम् अधिकं भविष्यति तेभ्यः पृथक् प्रतिबन्धाः प्रवर्तयिष्यन्ते। रूस भारत चीन देशानां विदेशमन्त्रिणां 18 सम्मेलनं सम्पन्नं जातम्। यस्मिन् सम्मेलने देशत्रयस्य मध्ये सहयोग संवर्धनार्थं क्षेत्रीयाणि अन्ताराष्ट्रीयाणि च प्रकरणानि
परिचर्चितानि। उपवेशने विदेशमन्त्री एस जयशङ्करः भागं गृहीतवान्। अपि च उपवेशने देशत्रयेण अपि शान्तिं सन्धारणार्थम् आतङ्की सङ्घटनानाम् उन्मूलने बलं प्रदत्तम्। समस्ताः वैश्विकदेशाश्च अध्यर्थिताः यत् ते सामूहिकविनाशस्य आयुधानि शस्त्रास्त्राणि च आतङ्कवादिनां हस्तेषु गमनात् निरुध्यन्ताम् इति। देशत्रयेण अपि अफगानिस्तान देशे विनैव अवरोधं मानवीयसहयोगार्थं बलं प्रदत्तं। साकमेव उक्तं यत् अन्यदेशेषु आतङ्की गतिविधीनां कृते अफगान धरायाः उपयोगः न भवेत्। In line with our commitment to the well-being of Afghan people, we have offered supply of 50,000 metric tons of wheat to Afghanistan to address the drought situation. BRIC countries need to work together to ensure that humanitarian assistance reaches the Afghan people without hindrance and without politicization. आगामी मासस्य षष्ठ्यां दिल्ल्याम् एकविंशं भारत-रूस वार्षिकशिखरसम्मेलनम् आयोजयिष्यते। एतस्मिन् अवसरे रूसस्य राष्ट्रपतेः व्लादिमीर् पुतिनस्य प्रधानमन्त्रिणः मोदिनश्च मध्ये राजनीतिकरक्षा समेतानां नैकेषां विषयाणां मन्त्रणा भविष्यति। शिखरसम्मेलनतः प्राक् उभयोः देशयोः विदेशमन्त्रिणोः रक्षामन्त्रिणोश्च मध्ये चापि वार्ता भविष्यति। The President of the Russian Federation, His Excellency Mr. Vladimir Putin, will pay an official visit to New Delhi on 6th December 2021 for the 21st India-Russia Annual Summit with Prime Minister Shri Narendra Modi. The last India-Russia Annual Summit was held in September 2019 during the visit of Prime Minister Shri Narendra Modi to Vladivostok in Russia. The annual summit could not take place in 2020 due to the COVID-19 pandemic situation. This will be the first face-to-face meeting between the two leaders after their meeting on the sidelines of the BRIC summit in Brasilia in November 2019. The leaders will review the state and prospects of bilateral relations and discuss ways to further strengthen the strategic partnership between our two countries. उपराष्ट्रपतिः एम वेंकैया नायडुः नवदिल्ल्यां वरिष्ठपत्रकारस्य डॉक्टर ए सूर्यप्रकाशस्य लोकतंत्र राजनीति और धर्म इत्याख्यस्य पुस्तकस्य आङ्ग्लभाषायां च तस्य पुस्तकस्य लोकार्पणम् अपि कृतवान्। एतत् पुस्तकं प्रभातप्रकाशनेन प्रकाशितमस्ति। अस्मिन् अवसरे उपराष्ट्रपतिना डॉक्टर सूर्यप्रकाशः मङ्गलवचोभिः वर्धापितः। प्रोक्तं च यत् भारतं विश्वस्य बृहत्तमं लोकतान्त्रिकं धर्मनिरपेक्षं च राष्ट्रमस्ति। सर्वेषां धर्माणां सम्मानः अस्माकं परम्परा अस्ति। लोकतन्त्रः पारेशतं वर्षेभ्यः अस्माकं संस्कृतेः अंगत्वेन विराजते। हमारे संविधान और हमारे लोकतांत्रिक व्यवस्था, मुझे लगता है इस दुनिया में इतने विविधता भर देश दूसरा कोई नहीं है और इतने लोकतांत्रिक देश दूसरा कोई नहीं है। वरिष्ठः पत्रकारः डॉक्टर ए सूर्यप्रकाशः उक्तवान् यत् वैदेशिकसञ्चारमाध्यमाः भारतस्य छविं दूषयितुं प्रयासपराः सन्ति। प्रायः 80 देशानां संविधानस्य अध्ययनस्य अनन्तरम् एतद् अवगतं यत् भारतं सर्वेषु पक्षेषु श्रेष्ठतमम् अस्ति। संस्कृत चलचित्र जगति एका अन्या कीर्तिमत्ता स्थापयति एकः केरल राज्यीयः यदु विजय कृष्णन् इत्याख्यः युवकः। ध्येयमस्ति यत् यदु विजय कृष्णन् विनिर्मितं भगवदज्जुकम् इति नामधेयं चलच्चित्रम् इफ्फी महोत्सव निर्देशकेन चैतन्यप्रसादेन भृशं प्रशंसितं, किञ्च चलच्चित्रवृन्दम् अपि अभिनन्दितम्। भगवदच्चुकम् इति संस्कृते निर्मितस्य चलच्चित्रस्य कथानकं सप्तमशताब्दीय नाट्यग्रन्थतः उद्धृतमस्ति। अत्रावसरे यदु विजयकृष्णन् उक्तवान् यत् एतत् चलच्चित्रं भारतीय पनोरमा इत्यत्र चितं प्रदर्शितञ्च अस्ति। अनेन एतदपि प्रोक्तं यत् एतत् संस्कृतचलच्चित्रम् OTT मञ्चेषु अपि प्रदर्शयिष्यते।
My first, my debut film, and I'm really excited that it got selected here. And the current scenario is very motivating for us because of the rise in dominance of OTT. Language is not at all a barrier now. With the help of subtitles, anyone from anywhere can watch our film. And we chose, unlike previous Sanskrit films, I chose a comedy subject which is based on a 7th century play. सद्यैव भारत सर्वकारेण पद्मश्री इति सम्मानेन सम्मानितः काश्याः मनीषीमूर्धन्यः परं वैयाकरणः आचार्यो रामयत्न शुक्लवर्यः बनारस हिंदू विश्वविद्यालये संस्कृतजगतः शिक्षकैः वाराणसीस्थैः संस्कृतानुरागिभिः संस्कृतसमाराधकैः आचार्यैश्च अभिनन्दितः। विश्वविद्यालयस्य संस्कृतविद्याधर्मविज्ञानसंकाय पक्षतः एषः अभिनन्दनकार्यक्रमः आयोजितः आसीत्। एतस्मिन् कार्यक्रमे वैदिकविज्ञानकेन्द्रद्वारा वार्षिकं पञ्चाङ्गम् अपि मनीषिणाम् उपस्थितौ लोकाय अर्पितम्। पञ्चाङ्गम् इति भारतीयकालगणनायाः अनुसारेण सूक्ष्मगणितीयपद्धतिम् अवलम्ब्यते। यह भारतीय संविधान दिवसम् उपलक्ष्य आयरलैंड देशस्य भारतीय दूतावासस्य राजदूतः अखिलेश मिश्रः संस्कृत भाषायां भारतीय संविधानस्य प्रस्तावनां पठितवान्। तस्य संस्कृतेन भारतीय संविधानस्य प्रस्तावना पठनं विविधेषु सामाजिक सञ्जालेषु जनैः भृशं रुच्यते श्लाघ्यते च। वयं भारतस्य जनाः भारतं संपूर्ण प्रभुत्व संपन्नं समाजवादिनं संप्रदाय निरपेक्षं लोकतंत्रात्मकं गणराज्यं विधातुं तस्य समस्तान् नागरिकांश्च सामाजिकं आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्तेः आस्थायाः धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठायाः अवसरस्य च समतां प्रापयितुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकतायाः अखण्डतायाश्च सुनिश्चायिकां बन्धुतां वर्धयितुं कृतदृढसङ्कल्पाः अस्याम् अस्मदीयायां संविधानसभायाम् अद्य एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।